विद्या ददाति विनयम विनयाद् याति पात्रताम। पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्या विनयादि गुणैः संपन्नाः संस्कृतसुरभारती समुपासकाः वार्तावली समीक्षकाः प्रियदर्शकाः वार्तावल्याः नवाधिक-500तमे एतस्मिन् अंके अहं गवीश द्विवेदी अभिवादये सर्वान्। संस्कृतानुरागिभ्यः सहृदयेभ्यः दर्शकेभ्यः मम लतावशिष्ठस्य अपि अभिवादनम् अस्तु। दर्शकाः, जानीमः एव यत् संस्कृतवाङ्मये जीवनस्य विविधज्ञानम् अन्वितमस्ति। एतस्मिन् च ज्ञानराशौ मनुष्येभ्यः परमकल्याणकारिणः केचन आचरणयोग्याः विषयाः उक्ताः सन्ति। के सन्ति ते आचरणीयाः विषयाः? आयान्तु अवगच्छामः एतदङ्कीयेन सुभाषितेन। विद्याभ्यासस्तपो ज्ञानम् इन्द्रियाणां च संयमः अहिंसा गुरुसेवा च निःश्रेयसकरं परम्। विद्याभ्यास, तप, ज्ञान, इंद्रिय संयम, अहिंसा और गुरु सेवा, ये आचरण मनुष्य के लिए परम कल्याणकारक होते हैं। Pursuit of learning, austerity, cognizance, control of the sense organs, non-violence, and honoring the preceptor. This code of conduct is instrumental to one's ultimate welfare. ननु सर्वान् आचरणयोग्यान् विषयान् अभिज्ञाय विद्याभ्यासिनः संस्कृतसेवापराः वयं जगति जायमानाः घटनाः अपि जानीयाम। तदर्थम् आश्रयणीयाः अस्माभिः प्रवाहि वार्ताः, यत्र सप्ताहावधौ घटिताः प्रमुखाः काश्चन वार्ताः प्रस्तूयन्ते। प्रधानमंत्री नरेंद्र मोदी नवदिल्ली स्थित विज्ञान भवने ज्ञान भारतम इत्येतं वेब पटलं शुभारम्भितवान्। यद्धि पाण्डुलिपीनाम् अङ्गीकरणाय, संरक्षणाय अथ सर्वजनान् यावत् पाण्डुलिपीनां सरलतया प्रापणाय समर्पितः एकः आङ्गिकीयः मञ्चः अस्ति, तावत् केन्द्रीय संस्कृति पर्यटन मन्त्री गजेन्द्र सिंह शेखावतः उक्तवान् यत् वर्तमानसमये भारते सांस्कृतिक पुनर्जागरण कालाय अस्माकं प्राचीन पाण्डुलिपयः सन्ति महत्वपूर्ण स्तम्भत्वेन। प्रधानमंत्री नरेंद्र मोदी अथ फ्रांस देशस्य राष्ट्रपतिः इमैनुअल मैक्रोन् इत्येषः दूरभाषमाध्यमेन द्विपक्षीय सम्बन्धानां प्रगतिम् अभिलक्ष्य संवादं कृतवन्तौ। यूक्रेन संघर्षस्य शीघ्रं समापनं भवेत् एतदर्थं क्रियमाणेषु प्रयासेषु चर्चा उभयोः मध्ये समाचरिता। प्रधानमंत्री नरेंद्र मोदी हिमाचल प्रदेशोत्तराखण्ड पञ्जाब राज्येषु जलौघ दुष्प्रभावितानां स्थलानां वायवीयं सर्वेक्षणं विहितवान्। तदनु प्रधानमंत्री आपद्दुष्प्रभावितैः पीडितैः समं संवादं समाचर्य साहाय्योद्धार कार्येषु संलग्नान् केन्द्र राज्य आपदुद्धार कर्मिणः अपि मिलितवान्। प्रधानमंत्री नरेंद्र मोदी कतर देशस्य अमीर इति पदासीनेन शेख तमीम बिन हमद अल थानी इत्येतेन समं दूरभाषिकं संवादं कृतवान्। सहैव कतर देशे क्षेत्रीय शान्तिं स्थिरतां च संवर्धयितुं प्रवर्तमानं कार्यजातम् उद्दिश्य प्रधानमंत्री मोदी कतर प्रमुखस्य भूमिकां प्रशंसितवान्। देशस्य 15उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः संवृत्तः। राज्यसभायाः च सभापतेः अपि पदभारं सम्भालितवान् सीपी राधाकृष्णन् वर्यः। तावत् संसदीय कार्यमन्त्री किरेन रिजिजुः, राज्यसभायाः उपसभापतिः हरिवंशः, अन्ये च मन्त्रिणः नवनिर्वाचिताय उपराष्ट्रपतये सीपी राधाकृष्णन् वर्याय वर्धापनानि प्रदत्तवन्तः। भारत यात्रायां समागतः मॉरिशस देशस्य प्रधानमन्त्री डॉक्टर नवीन चन्द्र रामगुलामः सपत्नीकं वाराणस्यां काशी विश्वनाथ मन्दिरस्य अथ अयोध्यायां प्रतिष्ठितस्य भगवतः श्रीरामस्य बालस्वरूपस्य दर्शनं पूजनं च कृतवान्। तावत् भारत मॉरिशस देशयोः मध्ये विज्ञान प्रौद्योगिकी सामुद्रिक विज्ञान कार्मिक प्रशिक्षण विद्युत क्षेत्रेषु सहयोगं समेत्य लघु विकास सहकारी अनुदानस्य द्वितीय चरणस्य कार्यान्वयनाय सहमतिः समाचरिता। नेपाल देशे सुशीला कार्की इत्येषा मध्यवर्ति प्रशासने प्रधानमन्त्री पदभारं सम्भालितवती। शीतलनिवासे पदगोपनीयतायाः शपथं स्वीकृतवती। तावत् प्रथमे मन्त्रिमण्डलोपवेशने सामान्य निर्वाचनपरम् उपस्थापितवती प्रस्तावम् असौ। जापानदेशे अद्य प्रभृति समारभते वर्ल्ड एथलेटिक्स चैंपियनशिप इत्येषा प्रतियोगिता। भारतीय दलस्य नेतृत्वं कुर्यात् ओलम्पिक पदविजेता नीरज चोपड़ा इत्येषः।
संसरणशीले इह संसारे विविध घटनाः कार्यक्रमाः निरन्तरं प्रवर्तन्ते। परं तेषु प्रवर्तमानेषु विविध कार्यक्रमेषु केचन भवन्ति तथाविधाः कार्यक्रमाः ये अस्मभ्यम् उपकारकाः भवन्ति। शिक्षक सम्मानपरः पुरस्कार प्रदान कार्यक्रमः अपि तेषु कार्यक्रमेषु अन्यतमः एव। सत्यं, प्रत्येकमपि जनस्य जीवने शिक्षकस्य महती भूमिका भवति। वस्तुतः शिक्षकः एव कस्यचित् विद्यार्थिनः भाग्यविधाता अपि भवति। तस्मादेव प्रतिवर्षं पुरस्कार प्रदान पुरस्सरं शिक्षकाणां मानं गौरवं वा अभिवर्धयति भारत प्रशासनम्। संस्कृत शिक्षकाः अपि अत्रैव राष्ट्रिय शिक्षक पुरस्कारेण सभाजिताः भवन्ति। अयन्तु वृत्तेन सविस्तरं जानीमः एतस्मिन् सन्दर्भे। प्रेरकः सूचकश्चैव, वाचको दर्शकस्तथा, शिक्षको बोधकश्चैव, षडेते गुरवः स्मृताः। सत्यमार्गप्रदर्शकः, संप्रेरकः, संसूचकः, अध्यापकः अथ बोधकः एव भवति वस्तुतः शिक्षकः गुरुः वा। शिक्षा महत्वख्यापकाः सन्ति वेद ब्राह्मणोपनिषदादयः अनेके सनातन ग्रन्थाः, यत्र प्राचीनकालतः एव समाज समुत्कर्षाय शिक्षकाणां समर्पणभाव प्रसङ्गः व्यापकदृष्ट्या अस्ति बहुधा सुवर्णितः। एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। समाजस्य सततं समुत्कर्षतां कामयमानाः सर्वस्वसमर्पणशीलाः शिक्षकाः शिक्षाक्षेत्रे सदैव नवत्वप्रकाशने भवन्ति समुद्यताः। एतेषु एव शिक्षकेषु सन्ति सर्वथा सर्जनात्मकता सम्प्रेरिताः संस्कृतशिक्षकाः अपि, ये हि सदैव संस्कृताध्ययनाध्यापनक्रमे नवाचारतां रोचकतां च समानेतुं सन्ति सततं संलग्नाः। शिक्षकाः भवन्ति भविष्यनिर्मातारः, अतः सम्प्रेरकान् शिक्षकान् इतोपि सम्प्रेरयितुं शिक्षकाणां योगदानमहत्त्वं च प्रकाशयितुं प्रतिवर्षं सेप्टेम्बर् मासस्य 5 दिनाङ्के समाचर्यते शिक्षक दिवसः। एक शिक्षक सिर्फ वर्तमान नहीं होता है, बल्कि देश की भावी पीढ़ी को भी वो गढ़ता है, वो भविष्य को निखारता है। नातिचिरमेव समायोजिते शिक्षक दिवसावसरे राष्ट्रपतिपदासीनया द्रौपदी मुर्मू वर्यया विविधेषु क्षेत्रेषु महनीयं योगदानं कृतवन्तः 66 शिक्षकाः सगर्वं सम्मानिताः। तत्र संस्कृतक्षेत्रीयः नवदिल्ली स्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य शैक्षणिक परियोजना प्रकाशनानुभागस्य संयुक्त निदेशकः प्रोफेसर गणेश तिम्मण्ण पंडित इत्यसौ अपि पुरस्कृतः जातः। ज्ञान की ज्योति जलाने वाले, विद्यार्थियों के जीवन को दिशा देने वाले, ज्ञान ज्योतिः प्रदीपकः, विद्यार्थी जीवनस्य पथ प्रदर्शकः, संस्कृत शिक्षां प्रति समर्पित जीवनः अस्ति प्रोफेसर गणेश तिम्मण्ण पंडितः। सकल विद्या संपोषके संस्कृत क्षेत्रे इतोपि नवतां समानेतुं कार्यलग्नाय प्रोफेसर गणेश तिम्मण्ण पंडित इत्येतस्मै प्रदत्तं गतः एषः राष्ट्रिय शिक्षक पुरस्कारः संस्कृत जगतः कृते निश्चयेन अस्ति नवोत्साह संवर्धकः, गौरवावहः, शिक्षाप्रदः अथ संस्कृत विद्वद्भ्यः शिक्षकेभ्यः च नूनं हि
महान् सन्तोषप्रदः। लता वसिष्ठकृतं वार्तावलीवृत्तं डीडी न्यूज़। शिक्षकाः, आचार्याः, गुरवः च निरन्तरं समाराधनीयाः सर्वैः अपि, यतः एतेषां मार्गदर्शनेन एव वयं सत्पथे अग्रेसराः भवामः। निश्चयेन दर्शकाः संस्कृतजगतः विशिष्टः कश्चन सन्मार्गप्रदर्शकः आचार्यः अपि ऐषमः राष्ट्रियशिक्षकपुरस्कारेण राष्ट्रपतिवर्यया शिक्षकदिवसावसरे सभाजितः। एषः आचार्यः अस्ति नवदिल्लीस्थितस्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य प्रोफेसर् गणेशपण्डितवर्यः। तृतीयप्रभागे असौ एव अस्ति अद्य संवादातिथिः। आयान्तु शृणुमः तदीयान् विचारान्। नमः सर्वेभ्यः दर्शकेभ्यः। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रकाशन विक्रयण विभागस्य संयुक्त निदेशकाय प्रोफेसर गणेश तिम्मण् पंडितवर्याय सस्वागतं नमः। महोदय, इदानीमेव भवान् वस्तुतः विशिष्टं पुरस्कारम् अर्जितवान्। राष्ट्रीय शिक्षक पुरस्कार रूपं सम्माननम् अत्र भवते प्रदत्तं गतम्। अहं ज्ञातुकामः यत् एतस्मिन् वर्षे एकाकी एव संस्कृताचार्यः भवान्। कथम् अनुभवति, का च अपेक्षा भवदीया? सर्वेभ्यः वार्तावल्याः दर्शकेभ्यः एवं अधिकारिभ्यः मम नमस्काराः। पुरस्कारः सर्वस्यापि आनन्दाय कल्पते। सत्यम्। अस्माकं संस्कृतक्षेत्रे गुरुशिष्यपरम्परा प्रचलति। भारतीयज्ञानपरम्परायाः नामान्तरमेव गुरुशिष्यपरम्परा इत्यपि वक्तुं शक्यते। तर्हि मम पुरस्कारस्य पृष्ठतः मम गुरुजनानां योगदानं वर्तते। गुरुरेव गतिः गुरुरेव मतिः इति उच्यते। गुरुवृत्त्यनुरोधेन न किञ्चिदपि दुर्लभम् इत्यपि उच्यते। अतः समेषां गुरुजनानाम् आशीर्वादेन मया अयं पुरस्कारः अधिगतः इत्यतः तेषामेव तत्र अनुग्रहविशेषः अत्र कारणम् इति अहं भावयामि। आहत्य 81 संख्याकाः शिक्षकाः तत्र पुरस्कारं प्राप्तवन्तः। तेषु केवलम् एकः एव, परन्तु समग्रस्यापि भारतीयज्ञानभाण्डागारस्य मूलं भवति संस्कृतं। संस्कृते कृषिविज्ञानमपि अस्ति, संस्कृते कृषिशास्त्रमस्ति, विधिशास्त्रमस्ति, प्रविधिः वर्तते। तर्हि एतेषु क्षेत्रेषु यदपि वैशिष्ट्यं वर्तते तत्र नवाचारं कृत्वा वयं प्रदर्शयामः चेत् कदाचित् कालान्तरे नाम अग्रिमवर्षे इतोपि अधिकाः पुरस्काराः संस्कृतज्ञेभ्यः लभ्येरन् इति अहं भावयामि। विज्ञानस्य विविधाः शाखाः भवन्ति, संस्थानानि अनेकानि भवन्ति, विश्वविद्यालयाः शाखाः आधृत्य पृथक् पृथक् भवन्ति। तर्हि का बाधा अत्र? वस्तुतः वैदिकं वाङ्मयम् आश्रित्य वैदिकविश्वविद्यालयाः सन्ति संस्कृतस्य, लौकिकम् आश्रित्य लौकिकाः विश्वविद्यालयाः अपि। तथापि यथा विज्ञानस्य बह्व्यः शाखाः, तथा अत्र कथं न भवितुमर्हः? काः बाधाः भवद्दिशा? संस्कृतम् इत्युक्ते शान्तिमन्त्रः, सहनावतु सहनौ भुनक्तु इति, अथवा कालिदासस्य अभिज्ञानशाकुन्तलम् आश्रित्य यः पाठयति सः भवति संस्कृतशिक्षकः इति भ्रमः जनानां मनस्सु अद्यापि वर्तते। अतः संस्कृतं नाम एतावदेव, वेदपुराणानि नाटकानि इत्येव चिन्तयन्ति। अष्टाध्यायी वर्तते। इदानीम् अस्माकं शोधच्छात्राः अपि कदाचित् नवाचारं प्रति गच्छेयुः। कथं नवाचारः इत्युक्ते अष्टाध्यायीं वृद्धिरादैचतः आरभ्य पर्यन्तं वयं सूत्राणां विश्लेषणं कुर्मः चेत् तत्र नवाचारः भवितुं नार्हति। तर्हि अस्माभिः पाणिनेः कृषिविषयिणी दृष्टिः का अस्ति? एग्रोनोमी विषये सः किं वदति? तेन किं भवति? भारतीयकृषिशास्त्रं विकसितं भवति, भारतीयविज्ञानं विकसितं भवति, भारतीयगणितं विश्वाय समर्पितं भवति, एवमेव भारतीय अभियान्त्रिकी प्रस्फुटति। स्टेम् इति उच्यते, सैन्स् टेक्नालजी इंजीनियरिंग मैथमेटिक्स इति। तर्हि भारतीयविज्ञानस्य विषये, भारतीयगणितस्य विषये, भारतीयप्रविधेः विषये अस्माकं वाङ्मये, अस्माकं काव्येषु, शास्त्रेषु, नाटकेषु, दर्शनेषु यदपि उक्तमस्ति तत्सर्वं यदि वयम् उद्घाटयामः तर्हि अत्र कश्चन नवाचारः भवितुमर्हति। महोदय, उद्घाटनं तु नाम
क्षणिकम् अथवा क्वचित् सर्वथा स्फुटं न भवति, परन्तु भवति एव, परन्तु साक्षात् संस्थानादीनाम् उद्घाटनं तु नाम कठिनम्। उत्तमः प्रश्नः महोदय। तदर्थमेव केन्द्रीयसंस्कृतविश्वविद्यालयः माननीयकुलगुरोः सारथ्ये इदानीम् एकं संस्कृत उद्यमकेन्द्रं प्रतिष्ठापयितुम् उद्युक्तः अस्ति। एवम्। एतद् आङ्ग्लभाषायाम् उच्यते संस्कृत इन्क्युबेशन् सेण्टर् इति वक्तुं शक्यते। अत्र काचित् सुस्थिरा वेदिका भवति। भवद्भिः उक्तं केवलम् उद्घाटनं नाम केवलं कथनं व्याख्यानम्। इदानीम् IKS विषये बहवः वदामः। वयं भारतीयज्ञानपरम्परायाः मूलं संस्कृतमस्ति, वेदेषु अस्ति, तथा अस्ति, एवमस्ति इति वदामः, परन्तु IKS प्रोडक्ट्स् विषये वयं न उपस्थापनं न कुर्मः। तर्हि भारतीयज्ञानपरम्पराश्रितपदार्थानाम् उद्यमत्वं वाणिज्यत्वं सम्पादनीयम् अस्ति। इदानीं कानि कानि वस्तूनि भारतीयज्ञानपरम्पराश्रितानि वस्तूनि सन्ति इति अस्माभिः चित्वा परिगणनं कृत्वा येषु येषु विषयेषु अस्माभिः नवोद्यमाः स्रष्टुं शक्याः तेषु तेषु विषयेषु येषां छात्राणाम् अभिरुचिः वर्तते, कौशलं वर्तते, ते तत्र तत्र नियोजनीयाः, प्रशिक्षणीयाः, तेभ्यः प्रशिक्षणम्। एतत् सर्वमपि अस्माकम् अनूचानम् इति यत् प्रतिष्ठानं भवति, संस्कृतोद्यमकेन्द्रम् इति, तद्वारा एतत् सर्वमपि कार्यम् अस्माभिः आरभ्यते, इतः परम् आरभ्यते। अस्तु, तर्हि NEP नाम राष्ट्रियशैक्षिकनीत्यनुगुणमेव सर्वमेवं क्रियमाणं स्यात् भवद्भिः नाम अन्यैः अपि शिक्षकैः सम्मिल्य। वस्तुतः एतस्य प्रतिफलनं कदा दृष्टिगतं भवेत्? यतोहि NEP इत्यस्य विषये नाम 5 वर्षाणि अतीतानि। सर्वविधकार्यक्रमः अस्माभिः राष्ट्रियशिक्षानीत्यनुगुणमेव वयं कुर्मः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य कानिचन सूत्राणि सन्ति। यथा कारकाणि कति इति पृष्टे सति कारकाणि 6 इति वदामः। कर्ता कर्म च करणम् इति झटिति वयं वदामः। विश्वविद्यालयस्य उत्कर्षकराणि कारकाणि कानि इत्युक्ते वर्केडिवर्यैः उक्तं स्वाध्यायः, शिक्षा, शोधः, प्रवचनं, प्रशिक्षणं, प्रकाशनम्। एवं एतानि 6 कारकाणि भवन्ति। एतेषु अस्माभिः आचार्यैः वारं वारम् उच्यते शास्त्ररक्षणाय, शास्त्रस्य प्रचाराय न, अपि तु शास्त्रदृष्टेः विकासाय शास्त्राणि पठनीयानि इति। वयं कथं 6 कारकाणाम् अनुप्रयोगम् अत्र कर्तुं शक्नुमः इति। 3 यानि कारकाणि सन्ति, स्वाध्यायः, शिक्षा, शोधः इति आभ्यन्तरकारकाणि अस्माकं नाम शिक्षकाणां कारकाणि भवन्ति। एतेषु अस्माकं गतिः भवेत्, रुचिः भवेत्। यदि अहं स्वाध्यायशीलः नास्मि तर्हि फलं किमपि नास्ति। शिक्षापि सुशिक्षा प्राप्तव्या अस्ति, शोधः अपेक्षते, नो चेत् नवाचारः भवितुमेव नार्हति। एतेषां त्रयाणाम् आधारेण प्रवचनं भवेत्, प्रशिक्षणं भवेत्, प्रकाशनम् अतीव प्रधानं भवति। प्रकाशनम् इत्यस्य केवलं पब्लिकेशन् पुस्तकानां प्रकाशनम् इति नास्ति, प्रोडक्षन् अपि अत्र योजनीयम्। उत्पादनं, भारतीयज्ञानपरम्पराश्रित पदार्थानाम् उत्पादनम्। इदानीम् अस्माभिः एका पत्रिका चाल्यते, अन्ताराष्ट्रीयपत्रिका संस्कृतविमर्शः इति। तत्र विषयः प्रदत्तः आसीत् विशेषाङ्कस्य 64 कलाः इति। NEP 2020 प्रतिवेदने, राष्ट्रियशिक्षानीतेः प्रतिवेदने स्पष्टतया उल्लिखितमस्ति समग्रशिक्षायाः निमित्तं विविधविद्याध्ययनकेन्द्ररूपेण भारतीय उच्चशिक्षासंस्थानां परिवर्तनार्थं बाणभट्टस्य कादम्बर्याम् उल्लिखिताः याः कलाः सन्ति तासां गणना करणीया। स्किल् इण्डिया इति उच्यते, स्किल् डेवलप्मेण्ट् इति उच्यते। तत्र कलासु चौर्यकला अपि वर्णिता अस्ति। यथा एथिकल् हैकिङ्ग् इत्यादिकं यद् भवति तदपि चौर्यमेव भवति। यतः सा कला अस्ति, नृत्यकला अस्ति। न हि सर्वः सर्वं जानाति। यस्य यस्मिन् कलाविशेषे अभिरुचिः वर्तते सः इदानीम् अस्माभिः चेतव्यः। इदानीम् अस्माकं प्रधानं कार्यं भवति इतः परं विश्वविद्यालयस्य यस्यां कलायां रुचिः अस्ति तस्य कृते एका वेदिका कल्प्यते। समानशीलाः तस्यां वेदिकायां भवन्ति। तेभ्यः सर्वविधसौकर्याणि विश्वविद्यालयेन कल्प्यते। तेषां पञ्जीकरणमपि भवति। पञ्जीकरणं करणीयं। विना पञ्जीकरणं सर्वकारीय अनुमोदनेन विना किमपि वयम् आरभामहे उत्साहेन, आत्मोत्साहेन, तस्य गणना न भवति। तर्हि इदानीं संस्कृतक्षेत्रे नवोद्यमप्रोत्साहनकेन्द्रस्य महती आवश्यकता अस्ति। केवलं शास्त्रमधीतं शिक्षकः भविष्यामि इति वदामः चेत्
केवलम् एकैकस्यैव शिक्षकस्य गणना भवितुमर्हति। भारते समग्रभारते अखण्डभारते एकैकस्यैव गणना भवति चेत् कार्यं न सिद्ध्यति। अस्माकं बृहत् परिवारः वर्तते। नाम द्वित्राः उपायाः नाम विशिष्टाः उपायाः भवता तु निरूपिताः, तथापि अहं यथायुगं संस्कृतशिक्षणं विशिष्टं विधातुं किमपि नाम चिन्तनं भवत्कं नाम इतः पृथक् अपि किञ्चित् अस्ति भवत्पार्श्वे? न, इदानीं किमुच्यते, यावत् तैलं तावद् व्याख्यानम् इति उच्यते। केवलं व्याख्यानं वा उपविश्य प्रवचनेन वा कार्यं न सिद्ध्यति। one seeing is better than 1000 hearing इति। सहस्रवारं श्रवणापेक्षया एकवारं दर्शनम् उत्तमम् इति उच्यते। इदानीं कदाचित् किं भवति, सूत्रभाष्यवार्तिकाणां सम्बन्धं ज्ञातुं सः न शक्नोति छात्रः। यदि वयं दृश्यकणिकायां प्रदर्शयामः तर्हि छात्राः झटिति अवगच्छन्ति। डिजिटल संस्कृत लैब इत्यस्य निर्माणं करणीयं भवति। तदर्थं तन्माध्यमेन विविधतन्त्रांशानामपि निर्माणं करणीयं भवति। इदानीं केवलं सुधाखण्डेन केवलं पाठ्यपुस्तकेन कार्यं न सिद्ध्यति। बहु सम्यक् महोदय। वस्तुतः अस्मदीयाः येऽपि दर्शकाः सन्ति, भवदीयशिक्षणपद्धत्याः वैशिष्ट्यं ज्ञात्वा तत्र यत्किमपि योजनादिकं भवद् मनसि अस्ति तत्सर्वं ज्ञात्वा नूनम् आह्लादिताः भवेयुः। विशिष्टं किमपि तेऽपि कर्तुम् आत्मसात् कर्तुम् अपि ते सिद्धाः भवेयुः। अहं वार्तावलीगणपक्षतः अत्र भवते पुनरपि नाम धन्यवादान् आविष्करोमि। नमो नमः। धन्यवादाः सर्वेभ्यः दर्शकेभ्यश्च धन्यवादः। नमस्ते। शोभनः संवादक्रमः संस्कृतछात्रेभ्यः अथ सर्वेभ्यः संस्कृतश्रोतृवृन्देभ्यः अत्यन्तं रोचेत संवादः एषः। वीक्षकाः, विशेषसंवादस्य अनन्तरं समयः आसन्नः सङ्गीतयुतायाः संस्कृतप्रस्तुतेः अवलोकनस्य। तर्हि प्रस्तुतिक्रमम् अग्रे सारयन्तः संस्कृतसङ्गीतनिर्झुरीक्रमम् अविलम्बं प्रस्तुमः अत्र। शरीरं सुरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातं मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। सुमधुरां प्रस्तुतिम् अवलोक्य आनन्दिताः वयम्। अथ अस्माकं दर्शकाः अपि अवश्यमेव आह्लादिताः स्युः। अवश्यमेव, यतः संस्कृतप्रस्तुतयः भवन्ति एव आह्लादकर्यः। परम् आह्लादक्रमस्य अवरोधः अत्रैव करणीयः, यतः कार्यक्रमाय निर्धारितः अर्धहोरावधिः समाप्तप्रायः। वार्तावल्याः एतस्य अङ्कस्य समाप्तिं घोषयन्तः भवदीयाः प्रतिक्रियाः काङ्क्षामहे वयम्। पौनः पुण्येन तदर्थं स्मार्यन्ते भवन्तः यदत्र प्रदर्श्यमानेषु सङ्केतस्थलेषु विशिष्य जनसञ्चारमाध्यमेषु स्वप्रतिक्रियाः सन्देशान् च अवश्यं लिखन्तु। दर्शकाः भवतां प्रतिक्रियाभिः परामर्शैः च ऊर्जान्वितः सन् संस्कृतकार्यार्थं सर्वदा तत्परः भवेत् वार्तावलीगणः इत्थं हि सम्प्रार्थ्य अत्रैव विरमामः। अग्रिमाङ्के च अवधानपूर्वकं विशिष्टां प्रस्तुतिमादाय उपस्थास्यामः। तावत् शुभं कामयामहे। नमो नमः। अरण्येन वा स्वस्य गेहेन कार्ये न देहे मनो वर्तते मे त्वनर्घे मनश्चेन्न लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। गुरो